ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। अद्य देशस्य अनेकेषु भागेषु सूर्यस्य उपासनायाः महापर्व छठ इति सूर्यषष्ठी आमान्यते। छठ पर्वणि सहभागी भवितुं लक्षशः श्रद्धालवः निजग्रामान् स्वीयगृहाणि स्वकीयानि कुटुम्बानि च प्रयाताः सन्ति। षष्ठीमाता सर्वेषां समृद्धये सर्वेषां च कल्याणार्थम् आशीर्वादान् दद्यात् इति प्रार्थये। सखायाः सूर्योपासनायाः परम्परायाः प्रमाणम् अस्ति यदस्माकं संस्कृतेः आस्थायाश्च प्रकृत्या सह कियान् गहनः संयोगः वर्तते। अस्याः पूजायाः माध्यमेन अस्माकं जीवने सूर्यप्रकाशस्य महत्त्वं व्याख्यातमस्ति। सहैव सन्देशः दीयते यद् उत्थानं पतनं च जीवनस्य अभिन्न भागः अस्ति। अतः प्रत्येकं स्थितौ अस्माभिः समानभावः सन्धारणीयः। छठमातुः पूजने नानाफलानां ठेकुआ इति चूर्णपिण्डानां च प्रसादः अर्प्यते। अस्य पर्वणः व्रतः कठिनतया साध्यः भवति। षष्ठी पूजनस्य अपरं वैशिष्ट्यमस्ति यद् अस्य पूजार्थं प्रयुक्तानि वस्तूनि समाजस्य विभिन्नजनैः सम्भूय सज्जीक्रियन्ते। अस्मिन् वेणुनिर्मितं कण्डोलं सूप्ली वा प्रयुज्यते। मृत्तिकादीपानां विशेषं महत्त्वं भवति। अस्य माध्यमेन समाजे चणकोत्पादकानां कृषकाणां वाताशकनिर्मातॄणां लघुद्यमीनां च महत्त्वं स्थापितमस्ति। तेषां सहकार्यं विना छठपूजनं सम्पन्नं न भवितुम् अर्हति। षष्ठी उत्सवः अस्माकं जीवने स्वच्छतायाः महत्त्वम् अपि सबलं बोधयति। अस्य पर्वणः आगमने मार्गाणां नदीनां घट्टानां जलस्रोतसां चेति सर्वेषामेव स्वच्छीकरणं सम्पाद्यते। सूर्यषष्ठी पूजनम् एक भारतं श्रेष्ठ भारतम् इत्यस्यापि उदाहरणं वर्तते। अद्य बिहारस्य पूर्वाञ्चलस्य च जनाः देशस्य कस्मिन्नपि भागे सन्ति तत्र षष्ठी उत्सवः सोपचारम् आयोजयन्ति। दिल्ली, मुम्बई सहितं महाराष्ट्रस्य विविध जनपदेषु, गुजरातस्य च विभिन्न भागेषु षष्ठी पर्वणः आयोजनं व्यापकस्तरेण सम्पाद्यते। अहं स्मरामि यत् पूर्वं गुजराते तावती छठ पूजा न भवति स्म, परं कालान्तरेण प्रायः अखिले गुजरात राज्ये छठ पूजायाः छटा विकीर्णा दृश्यते। एतद् दृष्ट्वा अहमपि अतीव प्रसन्नताम् अनुभवामि। साम्प्रतं वयं पश्यामः यद् विदेशेभ्यः अपि छठ पूजायाः कति भव्यचित्राणि प्राप्यन्ते। अस्य अर्थः यद् भारतस्य समृद्धदायः अस्माकम् आस्था च विश्वस्य प्रत्येकं भागे स्वीयाभिज्ञानं प्रसारयतः। अस्मिन् महापर्वणि भागं गृहीतवते प्रत्येकम् आस्थावते जनाय मम पक्षतः भूयस्यः शुभकामनाः विलसन्तु तराम्। मम प्रियाः देशवासिनः, सद्यः एव अस्माभिः पवित्रस्य षष्ठी पूजनस्य सूर्यपूजायाश्च विषये चर्चा विहिता। अतः कथं न वयम् अद्य सूर्यपूजया सहैव अस्य वराणामपि वर्णनं कुर्याम। सूर्यदेवस्य वरमेवास्ति सौर ऊर्जा। सौरोर्जा सन्दर्भे अद्य समग्रं विश्वं स्वीय भविष्यं परिलक्षयति। भारतस्य कृते तु सूर्यदेवः शताब्देभ्यः न केवलम् उपासनायाः अपितु जीवनपद्धतेः अपि केन्द्रम् अवर्तत। भारतम् अद्य स्वीय पारम्परिकानुभवानाम् आधुनिकविज्ञानेन सह संयोजनं विदधाति। तदैव वयं सौर ऊर्जया विद्युत् उत्पादकेषु बृहद्राष्ट्रेषु अन्यतमाः जाताः। सौरोर्जा कथम् अस्माकं देशस्य निर्धनानां मध्यमवर्गीयानां च जनानां जीवनं परिवर्तयति इत्यपि अध्ययनस्य विषयः अस्ति। तमिलनाडोः काञ्चीपुरे एकः कृषकः थिरुके एजिलन् अस्ति। तेन पीएम कुसुम योजनायाः लाभं गृहीत्वा स्वीय कृषिक्षेत्रे 10 अश्वशक्तियुक्तं सौरजलाकर्षण यन्त्रं स्थापितम्। इदानीं तेन स्वीयक्षेत्रेषु विद्युद्विषये न कश्चन अपि व्ययः कर्तव्यः अस्ति। असौ क्षेत्रेषु जलसेचनार्थं शासकीय विद्युदापूर्तौ आश्रितः नास्ति। एवमेव राजस्थानस्य भरतपुरे पीएम कुसुम योजनायाः अन्यः लाभार्थी कृषकः कमलजी मीणा अस्ति। कमल महोदयेन स्वीय क्षेत्रेषु सौर जलोत्तोलन यन्त्रं स्थापितं, येन तस्य व्ययः न्यूनीभूतः अस्ति। यदि व्ययः न्यूनीभवति तर्हि आयः अपि वर्धते।
कमल महोदयेन अन्ये लघुद्यमाः अपि सौरविद्युदा योज्यमानाः सन्ति। तस्य क्षेत्रे काष्ठानां गोमलानां च उत्पादाः कार्यन्ते, तेष्वपि सौरविद्युत् उपयुज्यते। असौ 10-12 जनेभ्यः वृत्तिमपि उपपादयति। कमलेन यस्याः कुसुमयोजनायाः लाभः अवाप्तः तस्याः गन्धः अन्येभ्यः अपि प्रसरति। सखायः अपि भवद्भिः कदापि चिन्तितं यत् एकमासस्य विद्युत् प्रयोगेण भवान् विद्युत् शुल्क प्रदानस्य स्थाने विद्युत् धनं प्राप्तुम् अर्हन्ति? सौरोर्जया एतत् सम्पादितमस्ति। कतिपयदिनपूर्वं भवद्भिः देशस्य प्रथमस्य सूर्यग्रामस्य गुजरातस्य मोढेरा इत्यस्य विषये प्रभूत चर्चा श्रुता स्यात्। मोढेरा सूर्यग्रामे अधिकांश गृहेषु सौरशक्त्या विद्युदुत्पादनम् आरब्धम्। इदानीं तत्रत्येषु बहुषु गृहेषु मासान्ते विद्युत् शुल्कपत्रं नागच्छति, अपितु विद्युतः अर्जनस्य धनादेशः प्राप्यते। एतद्दृष्ट्वा देशस्य अनेक ग्रामाणां जनाः मह्यं पत्राणि लिखित्वा अध्यर्थयन्ति यत् तेषां ग्रामः अपि सूर्यग्रामत्वेन स्वीकर्तव्यः। तद्दिनं दूरं नास्ति यदा भारते सूर्यग्रामनिर्माणं महज्जनान्दोलनं भविष्यति। मोढेरा ग्रामजनाः अस्य आरम्भं पूर्वमेव कृतवन्तः सन्ति। आगच्छन्तु मन की बात श्रोतृभिः साकं मोढेरावासिनां परिचयं कारयामः। अस्माभिः सह सम्प्रति दूरभाषेण श्रीमान् विपिन भाई पटेलः सम्बद्धः अस्ति। प्रधानमंत्री जी, विपिन भाई नमस्ते। पश्यतु, साम्प्रतं मोढेरा ग्रामः समग्र देशस्य कृते आदर्शरूपेण चर्चास्पदीभूतः। परं यदा भवन्तं स्वबान्धवाः परिचिताः च सर्वं पृच्छन्ति तदा भवन्तः तेभ्यः किं वर्णयन्ति? कः लाभः जातः? विपिन जी महोदय, जनाः अस्मान् पृच्छन्ति तदा वयं वदामः यत् पूर्वं यत्किमपि विद्युत् शुल्कं प्राप्यते स्म तदपि अधुना शून्यं जातम्। कदाचिच्च 70 रूप्यकाणि आगच्छति। परमस्माकं सम्पूर्ण ग्रामे आर्थिक दशा उत्कृष्टतरा जायते। प्रधानमंत्री जी, अर्थात पूर्वं या विद्युत् शुल्क चिंता आसीत् सा समाप्तास्ति? विपिन जी आम महोदय, तत् सम्यक् अस्ति। महोदय, अधुना तु ग्रामे चिंता नास्ति। सर्वे अनुभवन्ति यत् श्रीमता यत् सम्पादितं तदतीव सुष्ठु कृतमस्ति। ते प्रसन्नाः सन्ति महोदय, सर्वे आनन्दिताः सन्ति। प्रधानमंत्री जी, अधुना स्वीये एव गृहे विद्युत् यन्त्रालयस्य स्वामिनः जाताः सर्वे। आत्मनः गृहोपरि विद्युत् उत्पादनं जायते। विपिन जी आम महोदय, सम्यक् अस्ति। प्रधानमंत्री जी, तर्हि ग्रामस्य जनानाम् उपरि अस्य परिवर्तनस्य कीदृशः प्रभावः? विपिन जी महोदय, समग्र ग्रामस्य जनाः अधुना कृषिं कुर्वन्ति। यत् विद्युत् विषयिणी चिंता आसीत् तया ते मुक्ताः जाताः। विद्युत् शुल्कं न दातव्यमिति कृत्वा निश्चिन्ताः जाताः महोदय। प्रधानमंत्री जी, अर्थात विद्युत् शुल्कं समाप्तं, सौविध्यं च वर्धितम् अस्ति। विपिन जी समस्या आसीत् महोदय। यदा भवान् अत्र आगतवान् तदा 3 आयामी प्रदर्शन पुरस्सरम् उद्घाटनम् अभवत्। तदनन्तरं मोढेरा ग्रामे चाकचिक्यं जातम् महोदय। ये च सचिवाः आगताः महोदय। प्रधानमंत्री जी आम आम कथयतु। विपिन जी अनेन ग्रामः प्रसिद्धः जातः महोदय। प्रधानमंत्री जी आम, संयुक्त राष्ट्र संघस्य महासचिवस्य इच्छा आसीत्। सः मां सबलम् आग्रहं कृतवान् यत् भ्रात एतादृशं महत् कार्यं कृतवान् अस्ति, तर्हि अहं तत्र गत्वा द्रष्टुम् इच्छामि। प्रधानमंत्री जी अस्तु विपिन भ्रातः, भवते भवतः ग्रामजनेभ्यः च बहुशः शुभकामनाः व्याहरामि। अपि च अशेष विश्वं भवतः प्रेरणां गृह्णातु। एतच्च सौरोर्जाभियानं प्रतिगृहं प्रसरतु। विपिन जी अस्तु महोदय, वयं सर्वान् वक्ष्यामः यत् भ्रातः सौरसंयन्त्रं स्थापयतु, आत्मनः धनेन अपि स्थापयतु, तदापि बहु लाभः अस्ति। प्रधानमंत्री जी आम, जनान् बोधयतु। अस्तु, भूयस्यः शुभकामनाः। धन्यवादः भ्रातः। विपिन जी धन्यवादः महोदय, भवता सह वार्तालापेन मम जीवनं धन्यम् अभवत्। प्रधानमंत्री जी विपिन भ्रातः बहुशो धन्यवादाः। आगच्छन्तु, साम्प्रतं मोढेरा ग्रामे वर्षा भगिन्या साकमपि वार्तालापं कुर्मः। वर्षाबेन हरिः ओम, नमस्ते महोदय। प्रधानमंत्री जी नमस्ते नमस्ते वर्षाबेन, भवान् कथमस्ति? वर्षाबेन वयं बहु सम्यक् स्मः महोदय, भवान् कथमस्ति? प्रधानमंत्री जी अहं बहु कुशलः अस्मि। वर्षाबेन भवता सह वार्तालापेन वयं धन्याः स्मः महोदय। प्रधानमंत्री जी अस्तु वर्षाबेन। वर्षाबेन एवं प्रधानमंत्री जी भवती मोढेरा ग्रामे सैन्य परिवारेण सम्बद्धा अस्ति। वर्षाबेन अहं सैन्य परिवारेण सम्बद्धा सैनिकचरस्य भार्या अस्मि महोदय। प्रधानमंत्री जी तर्हि पूर्वं भारते कुत्र कुत्र गमनस्य अवसरः प्राप्तः? वर्षाबेन मया राजस्थाने, गान्धीनगरे, जम्मूनगरे, कचना, काञ्झोर इत्येतेषु क्षेत्रेषु वासस्य अवसराः लब्धाः।
तत्र बहु सौविध्यम् आसीत् महोदय। प्रधानमंत्री जी अस्तु, सेनायां सत्यां हिंदी भाषायाम् अपि सम्यक् वदति। वर्षाबेन आम् आम् मया अवगम्यते महोदय। प्रधानमंत्री जी मां बोधयतु, मोढेरा ग्रामे यत् महत् परिवर्तनं जातं, भवत्या छदेः उपरि सौर संयन्त्रं स्थापितम्, आदौ जनाः कथयन्तः स्युः तदा भवत्याः मनसि आगतं स्यात् एतस्य किम् अर्थः, एते किं कुर्वन्ति, किं भविष्यति, अपि एवं विद्युत् उत्पाद्यते वा, एते सर्वे शब्दाः इत्यादयः भवत्याः मनसि अवश्यमेव आगताः स्युः। इदानीं भवत्याः कः अनुभवः, अस्य कः लाभः जातः? वर्षाबेन महोदय, लाभः तु प्रभूतः जातः, लाभः एव लाभः अभवत् महोदय। भवतः प्रसादात् अस्माकं ग्रामे प्रतिदिनं दीपावली आचर्यते। वयं 24 होरापर्यन्तं विद्युतं प्राप्नुमः, शुल्कं सर्वथा न आगच्छति। अस्माकं गृहेषु अस्माभिः सर्वाणि विद्युत् यन्त्राणि आनीतानि महोदय। वयं सर्वं युञ्जामः भवतः कारणात्, शुल्कं न देयमिति कृत्वा वयं सर्वं स्वच्छन्दतया उपयोक्तुं शक्नुमः। प्रधानमंत्री जी एतत् सत्यम्, भवद्भिः अपि अधिकतमं विद्युत् उपयोगं कर्तुं मनः कृतं। वर्षाबेन कृतमस्ति महोदय, कृतमस्ति। सम्प्रति अस्माकं काचिदपि समस्या नास्ति। वयं वस्त्रक्षालनयन्त्रं, प्रशीतकं चेत्यादि सर्वं मुक्तचित्तेन चालयितुं शक्नुमः महोदय। प्रधानमंत्री जी तथा च ग्रामस्य शेषजनाः अपि अनेन कारणेन प्रसन्नाः सन्ति। वर्षाबेन बहु प्रसन्नाः सन्ति महोदय। प्रधानमंत्री जी अस्तु, भवत्याः पतिः तु तत्र सूर्यमन्दिरे कार्यं करोति, तत्र प्रकाश प्रदर्शनम् आयोजितम्, अतीव महदायोजनम् आसीत्। साम्प्रतम् अखिल जगतः अतिथयः आगच्छन्ति। वर्षाबेन विश्वस्य सर्वतः विदेशिनः आगन्तुं शक्नुवन्ति। भवता अस्माकं ग्रामः विश्वे प्रसिद्धः कृतः। प्रधानमंत्री जी तर्हि भवत्याः पत्युः कार्यं वर्धितं स्यात्। साम्प्रतम् एतावन्तः अतिथयः तत्र मन्दिरं द्रष्टुम् आगच्छन्ति। वर्षाबेन अहो चिन्ता नास्ति, कियदपि कार्यं वर्धतु महोदय, मम भर्तुः कृते कापि समस्या नास्ति, केवलं भवान् अस्माकं ग्रामस्य विकासं कारयतु। प्रधानमंत्री जी साम्प्रतं ग्रामस्य विकासः अस्माभिः सर्वैः मिलित्वा कर्तव्यः। वर्षाबेन आम् महोदय, वयं भवता सह स्मः। प्रधानमंत्री जी अहं मोढेरा ग्रामस्य जनान् अभिनन्दामि, यतो हि ग्रामजनैः एषा योजना स्वीकृता। तेषु विश्वासः जातः यद् वयं स्वीयगृहेषु विद्युतं निर्मातुं शक्नुमः। वर्षाबेन 24 होरापर्यन्तं महोदय अस्माकं गृहे विद्युत् अस्ति, अनेन वयं बहु प्रसन्नाः स्मः। प्रधानमंत्री जी अस्तु, मम पक्षतः भवद्भ्यः भूयस्य शुभकामनाः। यद्धनम् अवशिष्टमस्ति तस्य बालानां हिताय उपयोगं कुर्वन्तु, तस्य धनस्य सम्यक् उपयोगं कुर्वन्तु, येन भवतः जीवनस्य लाभः भवति। अहं भवद्भ्यः बहुशः शुभकामनाः व्याहरामि। सर्वेभ्यः मोढेरा जनेभ्यः अपि मम नमस्कारः। सखायाः वर्षा भगिन्या बिपिन भ्रात्रा च यत् कथितं तत् समग्रस्य देशस्य ग्रामाणां नगराणां च कृते प्रेरणास्पदम् अस्ति। मोढेरा ग्रामस्य एषः अनुभवः देशे सर्वत्र अनुकर्तुं शक्यते। सूर्यस्य शक्तिः इदानीं धनस्य रक्षणम्, आयस्य च वृद्धिं कारयिष्यति। जम्मू कश्मीरे श्रीनगरस्य एकः सखा मंजूर अहमद लहरवालः अस्ति। काश्मीरे शिशिरकारणेन विद्युद्व्ययः अत्यधिकः भवति। एतेन कारणेन मंजूरस्य विद्युत् शुल्कमपि 4000 रूप्यकेभ्यः अधिकं भवति स्म। परं यदा मंजूरेण स्वगृहे छदेः उपरि सौरसंयन्त्रं स्थापितं तदा तस्य व्ययः अर्धतः अपि न्यूनः अभवत्। एवमेव ओडिशा राज्ये कुन्नीदेउरी सौरोर्जाम् आत्मना साकम् अन्यासामपि महिलानां कृते वृत्तिमाध्यमत्वेन स्थापितां कुर्वती अस्ति। कुन्नी ओडिशा राज्यस्य केन्दुझर जनपदस्य करदापाल ग्रामे निवसति। असौ आदिवासी महिलाः सौरशक्तिचालितेन रिलिंग यन्त्रेण क्षौमं भ्रमयितुं प्रशिक्षयति। सौरयन्त्रस्य कारणेन एताभिः आदिवासी महिलाभिः विद्युत् शुल्कस्य भारः न वोढव्यः, तासां च आयः भवति। एषः एव सूर्यदेवस्य सौरशक्तेः वरम् अस्ति। वरदानस्य प्रसादस्य च यावान् विस्तरः भवति तावदेव शोभनतरं भवति। अतः मम प्रार्थना अस्ति, भवन्तः अपि एतस्मिन् अभियाने सम्मिलिताः भवन्तु, अन्यान् अपि योजयन्तु। मम प्रियाः देशवासिनः, अधुना अहं भवद्भिः सह सूर्यस्य विषये चर्चां करोमि स्म। सम्प्रति मम अवधानम् अन्तरिक्षदिशि जायते, यतः अस्माकं देशः सौरक्षेत्रे अपि अद्भुतं करोति। समग्रं विश्वम् अद्यत्वे भारतस्य उपलब्धिम् अवलोक्य विस्मयावहं वर्तते। अतः अहं चिन्तितवान् यत् मन की बात इत्यस्य श्रोतॄन् एतं विषयम् उक्त्वा तान् अपि प्रसन्नान् करोमि।
सखायः इतः कतिपयेभ्यः दिनेभ्यः पूर्वं भवन्तः लक्षितवन्तः स्युः यत् भारतं समकालमेव 36 उपग्रहान् अन्तरिक्षे समस्थापयत्। दीपावल्याः एकस्मात् दिनात् पूर्वं प्राप्तया सफलतया एकया दृष्ट्या अस्माकं यूनां परतया देशाय कश्चन विशिष्टः उपहारः वर्तते। अनेन शुभारम्भेण काश्मीरात् कन्याकुमारीं यावत् किंच कच्छात् कोहिमा पर्यन्तं समग्रे देशे डिजिटल इत्यङ्कीय सम्पर्कजालः इतोपि सुदृढः भविष्यति। अनेन साहाय्येन सुदूरस्थितानि क्षेत्राणि अपि देशस्य अन्यभागैः सह सरलतया संयुक्तानि भविष्यन्ति। देशः यदा आत्मनिर्भरः भवति तदा कथं नूतनतया साफल्यं प्राप्नोति इत्येतस्यापि इदं किञ्चन उदाहरणमेकं वर्तते। भवद्भिः सह संवादं कुर्वता मया सह प्राचीनः कालः अपि स्मर्यते यदा भारताय क्रायोजेनिक रॉकेट टेक्नोलॉजी इति क्रायोजेनिक क्षेपणी प्रविधि प्रदानार्थं निराकृतमासीत्। परन्तु भारतस्य वैज्ञानिकाः न केवलं स्वदेशीयं प्रविधिं विकासितवन्तः अपितु अद्य अस्य साहाय्येन समकालमेव 36 उपग्रहान् अन्तरिक्षं प्रति प्रेषयन्ति। अनेन शुभारम्भेण सह भारतदेशः वैश्विक व्यावसायिक विपणौ सुदृढः क्रीडकः सञ्जातः वर्तते। अनेन अन्तरिक्ष क्षेत्रे भारताय नैके मार्गाः उद्घाटिताः सन्ति। सखायः विकसित भारतस्य संकल्पम् आदाय अग्रेसरः अस्माकं देशः सर्वेषां प्रयासेन एव स्वीयं लक्ष्यं प्राप्तुं शक्नोति। भारते पूर्वम् अंतरिक्ष क्षेत्रं शासकीय व्यवस्थया एव परिसीमितम् आसीत्। यदा अंतरिक्ष क्षेत्रमेतत् भारतीय युवभ्यः भारतीय स्वायत्त क्षेत्रेभ्यः परिकल्पितं तदा आरभ्य अस्मिन् क्षेत्रे विस्मयावहं परिवर्तनं जायमानं वर्तते। भारतीयोद्योगाः नवव्यापारारम्भाः च अस्मिन् क्षेत्रे नवनवाचारान् नूतनाः प्रविधिः च संयोजयितुं संलग्नाः सन्ति। विशेषेण इनस्पेस साहाय्येन महत् परिवर्तनं जायमानं वर्तते। इनस्पेस माध्यमेन शासकीयेतर संस्थाभ्यः स्वीयं पेलोड्स निमित्तम् उपग्रह प्रक्षेपणस्य च सौविध्यं प्राप्यते। अहं विशिष्यतया नवोद्यमिभ्यः नवप्रवर्तकेभ्यः साग्रहं वदामि यत् ते अंतरिक्ष क्षेत्रे भारते विनिर्मीयमाणेभ्यः सदवसरेभ्यः लाभं प्राप्नुयुः। मम प्रियाः देशवासिनः, यदा छात्राणां युवशक्तीनां नेतृत्वशक्तीनां च संदर्भः आयाति तदा अस्माकं मनस्सु निष्प्रयोजकाः ताः एव प्राचीनाः नैकाः धारणाः सुदृढाः जाताः सन्ति। नैकवारं वयम् अनुभवामः यद् यदा छात्रशक्तिविषये चर्चा भवति छात्रसङ्घनिर्वाचनेन सह संयोज्य सा परिसीमिता क्रियते। परन्तु छात्रशक्तेः विषयः अत्यन्तं महान् विशालः च वर्तते। छात्रशक्तिः भारतं शक्तिमत् कर्तुम् आधारः वर्तते। अन्ततो गत्वा ये अद्यतनाः युवानः सन्ति ते एव भारतं 47+200 यावत् नेष्यन्ति। यदा भारतं शताब्दम् आचरिष्यति तदा यूनां शक्तिः, तदीयः परिश्रमः, स्वेदः, तदीया प्रतिभा च भारतं तत् औन्नत्यं प्रति नेष्यन्ति यस्य संकल्पः अद्य देशेन क्रियमाणः वर्तते। अस्माकम् अद्यतनाः युवानः येन प्रकारेण देशाय कार्यं कुर्वन्ति, राष्ट्रनिर्माणे च संलग्नाः सन्ति तद्दृष्ट्वा अहम् आत्मविश्वासेन परिपूर्णः अस्मि। येन प्रकारेण हैकोथॉन्स इति संगणकीये बहुजन समावेशे समस्यायाः समाधानं क्रियते, आरात्रिं च यावत् जागरणं कृत्वा कार्यं कुर्वन्ति इत्येतानि अत्यन्तं प्रेरणाप्रदायकानि सन्ति। गतेषु वर्षेषु एकं हैकोथॉन्स इत्यत्र देशस्य लक्षशः युवानः सम्मिल्य नैकानि समाह्वानानि साधितवन्तः, देशाय च नवीनानि समाधानानि प्रदत्तवन्तः। सखायः कदाचित् भवतां स्मरणे स्यात् यत् अहं लाल किला इति रक्तदुर्गात् जय अनुसन्धानमित्यस्य आह्वानं कृतवान् आसम्। एतं दशकं भारतस्य टेकाडे इति प्राबल्येन प्रविधि सामर्थ्यं कर्तुम् अहम् उक्तवान् आसम्। एतद्दृष्ट्वा मह्यम् अरोचत यत् अस्य नेतृत्वम् अस्माकम् IIT इत्यस्य छात्राः निरूढवन्तः सन्ति। अस्यैव अक्टोबर् मासस्य 14-15 इति दिनाङ्कयोः सर्वाणि 23 IIT संस्थानानि स्वस्य नवाचारान् अनुसन्धान परियोजनाः च प्रदर्शयितुं प्रथमवारम् एकत्रं समागतानि। अस्यां मेलायाम् आदेशात् चिताः छात्राः अनुसन्धातारः च 75 उत्तमाः परियोजनाः प्रदर्शितवन्तः।
स्वास्थ्य सेवा, कृषि, रोबोटिक्स, अर्धचालक, 5G संचार सदृशेषु विषयेषु परियोजनाः विनिर्मिताः आसन्। यद्यपि एताः सर्वाः परियोजनाः उत्तमोत्तमाः आसन्, परन्तु अहं कतिपयानां परियोजनानां विषये भवतां ध्यानम् आकृष्टुम् इच्छामि। यथा IIT भुवनेश्वरस्य एकेन गणेन नवजात शिशुभ्यः पोर्टेबल वेंटिलेटर इति विकासितं वर्तते। उपकरणमेतत् विद्युत् कोषेण सञ्चलति, किञ्च सुदूरवर्ति क्षेत्रेषु सरलतया एतस्य उपयोगः कर्तुं शक्यते। एतत् तादृशानां बालानां जीवनरक्षायै अत्यन्तम् उपयोगयोग्यं भवितुम् अर्हति येषां जन्म समयात् पूर्वं जायते। विद्युत् संवहनं वा, ड्रोन प्रविधिः वा, 5G इति वा भवतु, अस्माकम् अनेके छात्राः एतत् संयुक्तं प्रविधिं विकासयितुं संलग्नाः सन्ति। नैकानि IIT संस्थानानि सम्मिल्य एकस्याः बहुभाषिक परियोजनायाः सन्दर्भे अपि कार्याणि कुर्वन्ति, या स्थानीय भाषायाः अधिगमन प्रकारान् अतिसरलान् कुर्वन्ति। एताः परियोजनाः नूतन राष्ट्रिय शिक्षा नीतेः लक्ष्यं प्रापयितुम् अत्यन्तम् उपयोगिन्यः भविष्यन्ति। एतद् ज्ञात्वा अपि भवन्तः संतृप्ताः भविष्यन्ति यत् IIT चेन्नई, IIT कानपुरं च भारतस्य स्वदेशी 5G टेस्ट बेड् इति सज्जीकर्तुम् अत्यन्तं महत्त्वभूतां भूमिकां निरूढवती अस्ति। अयं निश्चयेन प्रशंसार्हः आरम्भः वर्तते। अहम् आशासे यत् भाविनी काले एतादृशाः नैके प्रयासाः दृष्टिपथि आयास्यन्ति। अहमेतदपि आशासे यत् IIT संस्थानतः प्रेरणां सम्प्राप्य इतर संस्थाः अपि स्वीयेन अनुसन्धानेन विकासेन च सम्बद्धान् क्रियाकलापान् सवेगं करिष्यन्ति। मम प्रियाः देशवासिनः, पर्यावरणं प्रति संवेदनशीलता अस्माकं समाजस्य प्रत्येकं कणे अन्तर्निहिता सन्ति, किञ्च अस्मान् परितः ताम् अनुभवितुं शक्नुमः। देशे एतादृशानां जनानां न्यूनता नास्ति ये पर्यावरणरक्षायै स्वीयं जीवनं समर्पयन्ति। कर्णाटकस्य बेंगलुरु नगरे निवसतः सुरेश कुमार महोदयात् वयं बहु किमपि अधिगन्तुं शक्नुमः। तस्मिन् प्रकृतिपर्यावरणयोः रक्षायै अद्भुतं समर्पणं वर्तते। 20 वर्षेभ्यः पूर्वं सः नगरस्य सहकारनगरस्य एकम् अरण्यं पुनरपि हरितं भरितं च कर्तुं सङ्कल्पं कृतवान्। कार्यमेतत् काठिन्ययुतम् आसीत्, परन्तु 20 वर्षेभ्यः उक्ताः पादपाः अद्य 40 फुट् मितम् उन्नताः विशाला च वृक्षाः जाताः। अधुना एतेषां सौन्दर्यं कस्यचन अपि मनः हरति। एतैः तत्र निवसतां जनानामपि गर्वानुभूतिः जायते। सुरेश कुमार महोदयः इतोपि एकम् अद्भुतं कार्यमपि करोति। सः कन्नड भाषां संस्कृतिं च संवर्धयितुं सहकारनगरे एकं बस शेल्टर बसयान स्थात्रमपि विनिर्मितवान्। सः शतशः जनेभ्यः कन्नड भाषया विलिखितानि ब्रास प्लेट्स् उपहारत्वेन प्रदत्तवान्। पर्यावरणं संस्कृतिः च एतद्द्वयमपि सहैव संवर्धतामिति चिन्त्यतां कियान् महान् विषयः अयं वर्तते। सखायः अद्यत्वे पर्यावरणानुकूलोत्पादम् अधिकृत्य जनेषु पूर्वापेक्षया क्वचित् अधिका एव जागरूकता दृश्यते। मह्यं तमिलनाडु वास्तव्यस्य एकस्य एतादृशस्य हृदयाह्लादितस्य प्रयासस्य विषये ज्ञातुम् अवसरः प्राप्तः। अयं श्लाघ्यः प्रयत्नः कोयम्बटूरस्थस्य अनायिकहि इत्यस्य आदिवासिनीनां महिलानाम् एकः गणः विद्यते। एताः महिलाः निर्याताय 10,000 पर्यावरणानुकूलान् त्रेताकोटा चायचषकान् विनिर्मितवत्यः सन्ति। विस्मयावहः विषयः अयं यत् चायचषकं विनिर्मातुं समग्रं दायित्वम् एताः महिलाः स्वयं निरूढवत्यः। कप क्ले मिक्सिंग इत्यारभ्य अन्तिमं बन्धनिर्माणं यावत् समग्रं कार्यं स्वयं कृतवत्यः। एतदर्थम् एताः प्रशिक्षणम् अपि प्राप्तवत्यः आसन्। एतादृशस्य प्रयासस्य यावती वा प्रशंसा क्रियेत सा न्यूना एव स्यात्। सखायः त्रिपुरायाः कतिपयाः ग्रामाः अपि उत्तमां शिक्षां प्रदत्तवन्तः सन्ति। जैवग्राम विषये भवन्तः तु अवश्यं श्रुतवन्तः स्युः, परन्तु त्रिपुरायाः कतिपयाः द्वितीयत्वेन जैवग्रामाः प्रगतसोपानम् आरूढवन्तः। जैवग्राम द्वितीयम् इत्यत्र अस्मिन् विषये बलं दीयते यत् प्राकृतिकापद्भिः जायमाना हानिः कथं वा न्यूनातिन्यूनं स्यात्। अत्र विविधैः उपायैः जनानां जीवनस्तरं समीचीनतमं कर्तुं पूर्णतया अवधानं क्रियते। सौरोर्जा, वातानुकूलः वायुः, मधुमक्षिका पालनं,
पर्यावरण सापेक्षा कृषिः, सौरोर्जा, जैववातिः, जैव उर्वरकाणि च इत्येतादृशेषु विषयेषु पूर्णतया अवधानं क्रियते। आहत्य अवलोकयामश्चेत् जलवायु परिवर्तन विरुद्धाभियानं जैवग्राम द्वितीयं बलवत्करिष्यति। अहं देशस्य विविध भागेषु वातावरण संरक्षणम् अधिकृत्य वर्धमानम् उत्साहं दृष्ट्वा आनन्दितः अस्मि। कतिपयेभ्यः दिनेभ्यः पूर्वमेव पर्यावरण रक्षायै समर्पितं जीवनं मिशन लाइफ इति भारते आरब्धं वर्तते। समर्पितं जीवनम् इत्यस्य साक्षात् सिद्धान्तः वर्तते मिशन लाइफ, यत् एतादृशी जीवनशैली सुवृद्धा भवेत् येन पर्यावरण हानिः न स्यात्। मम आग्रहः वर्तते यत् भवान् अपि मिशन जीवनं जानातु, तच्च आत्मसात् कर्तुं प्रयत्नं करोतु। सखायः, श्वः अक्टोबर मासस्य 31तमे दिने राष्ट्रिय एकता दिवसः अस्ति। सरदार वल्लभ भाई पटेल वर्यस्य जन्मजयन्त्याः पुण्यावसरः। अस्मिन् दिने देशस्य कोणे कोणे रन फॉर यूनिटी इत्यस्य आयोजनं क्रियते। एतत् धावनं देशे एकतासूत्रं दृढतरं विदधाति, अस्मदीयान् युवजनान् च प्रेरयति। इतः कतिपयेभ्यः दिनेभ्यः प्राक् एतादृशी एव भावना अस्माकं राष्ट्रिय क्रीडानां समयेपि अवलोकिता। जुड़ेगा इंडिया तो जीतेगा इंडिया इति लक्ष्येण साकं राष्ट्रिय क्रीडाः यत्र एकतायाः दृढतरं सन्देशं प्रादुः, तत्रैव भारतस्य क्रीडा संस्कृतिमपि वर्धयितुं सफलाः जाताः। भवन्तः एतत् ज्ञात्वा प्रसन्नाः भविष्यन्ति यत् भारते राष्ट्रिय क्रीडानाम् अधुनावधि यावत् बृहत्तमम् आयोजनम् आसीत्। अस्मिन् 36 क्रीडाः समावेशिताः, यासु 7 नवीनाः, 2 च नवीने योगासन मल्लखम्बेति स्वदेशी स्पर्धे अपि समावेशिते। सुवर्ण पदक विजेतृषु सर्वाग्रगामी वृन्दत्रयमासीत्। तेषु सेवानां वृन्दमासीत् महाराष्ट्र हरियाणा राज्ययोः वृन्दे चास्ताम्। एतासु क्रीडासु 6 राष्ट्रीय कीर्तिमानानि, प्रायेण 6 राष्ट्रीय क्रीडा कीर्तिमानानि अपि रचितानि। अहं पदक विजेतॄन्, नवीन कीर्तिमान अर्जकान्, आसु क्रीडा स्पर्धासु च सहभागिनाः सर्वान् क्रीडकान् वर्धापयामि। अहम् एतेषां क्रीडकानां स्वर्णिम भविष्यस्य शुभकामनामपि करोमि। सखायः, अहं तान् सर्वान् अपि हृदयेन प्रशंसे, ये नाम गुजराते आयोजितानां राष्ट्रिय क्रीडानां सफलायोजने स्वीयं योगदानं दत्तवन्तः। भवन्तः दृष्टवन्तः यत् गुजराते तु राष्ट्रिय क्रीडाः नवरात्र पर्वणः अवसरे आयोजिताः आसन्। अस्मात् क्रीडा योजनात् प्राक् मदीये मनसि अपि सद्यः आगतं यत् काले अस्मिन् सम्पूर्णेऽपि गुजराते एतेषाम् उत्सवानां व्यापृतत्वं भविता तदा जनाः आसां क्रीडानाम् आनन्दसन्दोहं कथं प्राप्स्यन्ति। एतावती बृहती व्यवस्था, अपि च अपरतः नवरात्रस्य गरबा प्रभृतीनां व्यवस्थापनं च, एतानि सर्वाणि कार्याणि गुजरात राज्यं युगपदं कथं कर्तुं शक्ष्यति। परं च गुजरात वास्तव्याः जनाः स्वीयेन आतिथ्य सत्कारेण सर्वान् अपि अतिथीन् प्रसन्नान् व्यदधुः। अहमदाबादे राष्ट्रीय क्रीडा स्पर्धावसरे येन प्रकारेण कला क्रीडा संस्कृतीनां संगमः अभवत्, सः उल्लासपूर्णः आसीत्। क्रीडकाः अपि दिवसावसरे यत्र क्रीडासु स्पर्धन्ते स्म, तत्रैव सायंकाले ते गरबा डाण्डियादि रङ्गेषु व्यापृताः भवन्ति स्म। ते गुजराती खाद्यस्य, नवरात्र पर्वणः च चित्राणि अपि सामाजिक संचार माध्यमेषु बहुशः संविभाजितवन्तः। एतदवलोकनं हि अस्माकं सर्वेषां कृते अतितराम् आनन्ददायकम् आसीत्। परमार्थेन एतादृशीभिः क्रीडाभिः भारतस्य विविधाः संस्कृतयः सम्यक्तया अवगताः भवन्ति। एताः एक भारतं श्रेष्ठ भारतम् इति भावनामपि तावतीमेव दृढतरां कुर्वन्ति। मम प्रियाः देशवासिनः, नवम्बर मासे 15 दिने अस्माकं देशः जनजातीय गौरव दिवसम् आयोजयिष्यति। भवन्तः स्मरन्तः स्युः, देशः विगते वर्षे भगवतः बिरसा मुण्डा वर्यस्य जन्म जयन्ती दिने आदिवासिनां रिक्थं गौरवं च उत्सवयितुम् अयं शुभारम्भं कृतवान्। भगवान् बिरसा मुण्डा वर्यः स्वीये अल्पे एव जीवनकाले आङ्ग्लशासनं विरुध्य लक्षशो जनान्
संघटितान् अकरोत्। सः भारतस्य स्वातन्त्र्यस्य आदिवासिनां च संस्कृतेः रक्षणार्थं निज जीवनस्य बलिदानम् अकरोत्। एतावत् सुबहु वर्तते यत् वयं धरती आबा बिरसा मुंडा वर्यतः शिक्षितुं शक्नुमः। सखायः यदा धरती आबा बिरसा मुंडा वर्यस्य सन्दर्भः आयाति अल्पस्य तस्य जीवनकालस्य विषये तदा वयं विचारयामः। अद्यापि वयं तस्मात् सुबहु ज्ञातुं शिक्षितुं च शक्नुमः। तथा च धरती आबा तु एतदपि उक्तवान्, एषा धरा अस्मदीया अस्ति, वयम् अस्याः रक्षकाः स्मः। तस्य वाक्ये अस्मिन् मातृभूमये कर्तव्यभावना अपि अस्ति। पर्यावरणस्य च कृते अस्माकं कर्तव्यानाम् अनुभूतिः अपि अस्ति। सः सर्वदेव विषयमेनं सबलं ख्यापितवान् यत् अस्माभिः अस्मदीया आदिवासी संस्कृतिः न कदापि विस्मर्तव्या। अस्याः किञ्चिदपि दूरे नैव गन्तव्यमस्ति। अद्यापि वयं देशस्य आदिवासी समाजेभ्यः प्रकृति पर्यावरण विषये सुबहु ज्ञातुं शिक्षितुं च शक्नुमः। सखायः विगते वर्षे भगवतः बिरसा मुंडा वर्यस्य जयन्त्यवसरे अहं रांचीस्थस्य भगवतः बिरसा मुंडा वर्यस्य संग्रहालयस्य उद्घाटन सौभाग्यं प्राप्तवान्। अहं युवजनान् साग्रहं कथयितुं वाञ्छामि यत् प्राप्ते सति काले ते अवश्यमेनम् अवलोकयितुं गच्छेयुः। अहं भवतः इदमपि सूचयितुम् इच्छामि यत् नवंबर मासे प्रथमे दिने अर्थात् परश्वः अहं गुजरात राजस्थानयोः सीम्नि स्थिते मानगढ़ इत्यत्र स्थास्यामि। भारतस्य स्वतन्त्रता संग्रामे अस्मदीये च समृद्धे आदिवासी रिक्थे मानगढ़स्य अतितरां विशिष्ट स्थानं वर्तते। अत्र 1319 वर्षस्य नवंबर मासे एकः भयानकः नरसंहारः अवर्तत, यस्मिन् आङ्ग्लजनाः स्थानीयान् आदिवासिनः निर्ममतया अघ्नन्। कथ्यते यत् अस्मिन् नरसंहारे सहस्राधिकाः आदिवासिनः स्वीय जीवनाहुतिम् अर्पितवन्तः। अस्य जनजातीय आन्दोलनस्य नेतृत्वं गोविन्द गुरुवर्यः अकरोत्, यस्य जीवनं प्रत्येकमपि जनस्य कृते प्रेरकम् अस्ति। अद्याहं तेषां सर्वेषाम् आदिवासी हुतात्मनां गोविन्द गुरुवर्यस्य च अदम्य साहसं शौर्यं च सादरं प्रणमामि। वयम् अमृतकालेऽस्मिन् भगवतः बिरसा मुंडा वर्यस्य, गोविन्द गुरुवर्यस्य, अन्येषां च स्वातन्त्र्य सैनिकानाम् आदर्शान् यावत्या दृढनिष्ठया पालयिष्यामः, अस्माकं देशः तावतीमेव उच्छ्रिततां स्प्रक्षति। मम प्रियाः देशवासिनः, आगम्यमाने नवंबर मासीय अष्टमे दिने गुरुपर्व अस्ति। गुरोः नानक देवस्य प्रकाश पर्व यावत् अस्मदीयायाः आस्थायाः कृते महत्वपूर्णमस्ति, तावदेव वयम् अस्मात् शिक्षितुम् अपि शक्नुमः। गुरुः नानक देवः स्वीयं सम्पूर्णमपि जीवनं मानवतायाः कृते प्रकाश प्रसारणे यापितवान्। विगतेषु केषुचिद् वर्षेषु देशः गुरूणां प्रकाशं प्रतिजनं प्रापयितुम् अनेकविधान् प्रयासान् व्यदधात्। गुरोः नानकदेवस्य 550तमं प्रकाशपर्व देशे विदेशेषु च व्यापकस्तरेण आमानयितुं वयं सौभाग्यं प्राप्तवन्तः। दशकानां प्रतीक्षानन्तरं करतारपुर साहिब वीथिकायाः निर्माणमपि तावदेव सुखदं वर्तते। कतिपयेभ्यः दिनेभ्यः प्रागेव अहं हेमकुंज साहिबस्य कृते रज्जुमार्गस्य शिलान्यासस्यापि सौभाग्यं प्राप्तवान्। अस्माभिः अस्मदीयानां गुरूणां विचारेभ्यः अनारतं शिक्षणीयम्। तेषां कृते समर्पितैः भाव्यम् अस्ति। अस्मिन्नेव दिने कार्तिक पूर्णिमा अपि अस्ति। अस्मिन् दिने वयं तीर्थेषु नदीषु च पुण्यावगाहनं कुर्मः, सेवां दानं च कुर्मः। अहं भवद्भ्यः सर्वेभ्यः एतेषां पर्वणां हार्दिकं वर्धापनं व्याहरामि। आगम्यमानेषु दिनेषु कतिपयानि राज्यानि नैजं राज्य दिवसमपि आयोजयिष्यन्ति। आन्ध्रप्रदेशः निज स्थापना दिवसम् आयोजयिष्यति। केरल राज्यं पिरावि इत्यस्य आयोजनं करिष्यति। कर्णाटक राज्यं राज्योत्सवम् आमानयिष्यति। एवमेव मध्यप्रदेशः, छत्तीसगढ़, हरियाणा इति राज्यद्वयमपि स्वीयं राज्यदिवसम् आयोजयिष्यति। अहम् एतेषां सर्वेषां राज्यानां जनेभ्यः शुभकामनाः प्रकटयामि। अस्माकं सर्वेषु राज्येषु अन्योन्यं शिक्षयितुं, सहयोक्तुं, सम्भूय च कार्याणि आचरितुं यः भावः यावान् दृढतरः भविष्यति, देशः तावानेव अग्रे गमिष्यति। विश्वसिमि वयम् अनया एव भावनया अग्रे सरिष्यामः। भवन्तः सर्वे स्वीयावधानं सन्धारयन्तु, स्वस्थाः च तिष्ठन्तु। मन की बात कार्यक्रमस्य आगामि मेलनं यावत् प्रस्थानार्थं माम् आज्ञापयन्तु। नमस्कारः, धन्यवादः। अभी आप
माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।